गणेशपुराणं क्रीडाखण्ड सप्तत्रिंशोऽध्यायः। शमीमन्दारमाहात्म्यम्। कीर्तिरुवाच कथं स्तुति कृताताभेस्तां मे वद महामुने। मुनिरुवाच श्रूयतां सा स्तुतिकीर्ते शृणुष्वावहिता च ताम्। तावोचो नमस्ते सर्वरूपाय सर्वान्तर्यामिणे नमः। नमः सर्वकृते तुभ्यं सर्वदात्रे कृपालवे। नमः सर्वविनाशाय नमस्तेऽनन्तशक्तये। नमः सर्वप्रबोधाय सर्वपात्रे खेलादये। परब्रह्मस्वरूपाय निर्गुणाय नमो नमः। चिदानन्दस्वरूपाय वेदानामप्यगोचर मायाश्रयायामेयाय गुणातीताय ते नमः। सत्याय सत्यरूपाय गुणाविक्षोभकारिणे शरणागतपालाय दैत्यदानवभेदिने नमो नानावताराय विश्वरक्षणतत्पर अनेकायुधहस्ताय सर्वशत्रुनिबर्हण अनेकवरदात्रे ते भक्तानां हितकारक। कवच एवं स्तुत्वा पुनर्नत्वा याचन्ति स्म वरान् बहून्। देवानां जलरूपाणां स्वरूपाणि प्रयच्छ भोः। न स्मृते सर्वदा ते स्यात् तथा कर्तुमेहार्हसि। गणेश उवाच ददामि वाञ्छितं वोऽहम् अनुष्ठानवशीकृतः। स्तुत्या न याशु सन्तुष्टस्तथास्तु वचनं तु वः। सावित्र्या वचनाज्जाता जलभूतासुराशुभाः। तद्वाक्यमन्यथा कर्तुं न हि शक्तः पितामहः। निजं स्वरूपं यास्यन्ति स्थित्वांशेन तथाविधान्। स्वाधिकारान् प्रपत्स्यन्ते नान्यथा भाषितं मम। शमीपत्रे पूजयन्तु यूयं देवास्तु मामिह। येनर्पितं शमीपत्रं भुवनं तेन चार्पितं। सुवर्णशतभाराणां फलं प्राप्तं न संशयः। कवच एवं ब्रुवते विघ्नेशे स्वरूपधारिणः सुराः। स्थित अंशा नदीरूपा ददृशोस्ते विनायकम्। तेऽपि सम्प्रार्थयामासुर्नत्वा स्तुत्वा गजाननम्। क्षमापराधं नो देव बुद्धिमोहव्यपाश्रयात्। त्यक्त्वा ज्येष्ठां भवन्तं च प्रारभामो यजिं च ताम्। दृष्टं तु तत्फलं सद्यः प्रसादात् ते पुनर्नवाः। जाता स्म परमानन्दं प्राप्ता स्म कृपया तव। एवमुक्त्वा पुपूजोस्ते शमीपत्रैर्विनायकम्।
सोऽपि तान् प्रतिनन्द्याथ विदधे विघ्ननाशनः ततस्ते सुन्दरां मूर्तिं कृत्वा पाषाणतः शुभाम् चतुर्भुजां करिकरान् अणां हेरम्बनामतः प्रासादं परमं कृत्वा स्थापयामासुरादरात् ऊचुश्च सर्वलोकानाम् उपकाराय ते सुराः इमं य पूजयेत् भक्त्या विद्याधीशं सुपत्तने तस्य प्रसन्नो भगवान् सर्वान् कामान् प्रदास्यति वन्दनात् स्मरणाद्वापि नमनान् नात्र संशयः या तत्रासीन्महामूर्तिर्मन्दारतरुनिर्मिता तां गृहीत्वा ययाविन्द्रः स्वपुरं परमर्धिमात् सपत्नीक पूजयते भक्त्येदानीमपि प्रभुः सर्वे देवा स्वस्वपदे ततो मन्दारवृक्षजाम् कृत्वा मूर्तिं गणेशस्य शमीपत्रैरपूजयन् मुदं प्रापु स्वयोषिद्भिरापुः कामाननुत्तमान् ब्रह्मा 12 वर्षाणि तपकृत्वा महत्तरं कृत्वा प्रसन्नं विघ्नेशं पुनर्यागम् अकारयत् सोऽपि मन्दारजामूर्तिं पुपूजे परमादरात् विघ्नराजस्य वरदां शमीपत्रैरनेकधा स्वर्णपत्रैश्च दूर्वाभिर्मन्दारैकेतकैरपि श्वेतदूर्वाङ्कुरैश्चापि सर्वकामफलप्रदा गृत्समदुवाच एवं ते वर्णितो मातर्महिमालेशतः शुभे मन्दारस्य च शम्याश्च श्रवणात् पापनाशनः ततः प्रभृति देवस्य प्रियात्यन्तं शमीशुभा अपोजीस त्वया ज्ञानात् तेनासो पुत्र उत्थितः मन्दारस्यापि महिमा मया सम्यक् निरूपितः इदानीमनुजानीहि गमिष्ये निजमन्दिरम् कवच श्रुत्वा च महिमानं सा शमीमन्दारसम्भवम् प्रणिपत्य मुनिं पुत्र जीवनं विससर्जः श्रुत्वेदमाख्यानवरं गणेशप्रीतिवर्धनं न स सङ्कष्टमाप्नोति सर्वान् कामान् लभेन्नरः यस्मरेत् प्रातरुत्थाय शमीं मन्दारमेव च गणेशं च तदा भक्त्या निष्पाप स सुखी भवेत् गणेशं च तदा भक्त्या निष्पाप स सुखी भवेत् इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते शमीमन्दारमाहात्म्यं नाम 37 अध्यायः।